दधतः क्षोणीयन्ता शतद्रुतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्को रथचरणपाणिः शर इति। दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेये क्रीडन्त्यो न खलु परतन्त्रा प्रभुधियः। हरिस्ते साहस्रं कमलबलिमाधाय पदयो यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा।